मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् प्रसिद्धं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम्
प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिद्धम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम्
प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् प्रसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम्
नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम्। ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, అలానే సబ్స్క్రైబ్ కూడా చేసుకోండి.